श्री काशी विश्वनाथो विजयतेतरः। इदानीम् अस्माभिः नागोजी भट्ट विरचितस्य परिभाषेन्दुशेखर ग्रन्थस्य अध्यापनं क्रियते। तत्र भवद्भिः सर्वैः छात्रैः ज्ञायते एव कश्चनपि ग्रन्थः यदा ग्रन्थकारेण क्रियते तस्य ग्रन्थस्य आदौ मङ्गलाचरणं विधीयते। तर्हि अयमपि ग्रन्थः परिभाषेन्दुशेखर नामधेयः यस्तावत् नागोजी भट्टेन विरचितः व्याकरणशास्त्रस्य कृते व्याकरणशास्त्रस्य अध्येतॄणां कृते च अत्यन्तम् उपकारकः वर्तते। अस्मिन् ग्रन्थे परिभाषाणां चर्चा कृता वर्तते। तत्र परिभाषा व्याकरणशास्त्रे द्वेधा सन्ति। एका परिभाषा पाणिनि उच्चरिता, यथा तस्मिन्निति निर्दिष्टे पूर्वस्य स्थाने अन्तरतमः इत्यादीनि परिभाषावचनानि साक्षात् भगवता पाणिनिना प्रोक्तानि। अन्याः काश्चन परिभाषाः एवं भूतापि सन्ति याः परिभाषाः पाणिनिना नैव प्रोक्ताः, किन्तु तासां परिभाषाणां व्याकरणशास्त्रप्रक्रियायाः कृते आवश्यकता भवति। सा परिभाषा पाणिनिना अनुच्चरिताः, ताः परिभाषाः पाणिनिना अनुच्चरिताः भवन्ति। ताः एव परिभाषाः अस्मिन् ग्रन्थरत्ने नागोजी भट्टेन व्याख्याताः सन्ति। अस्मिन् ग्रन्थे त्रीणि प्रकरणानि सन्ति। शास्त्रत्व सम्पादनोद्देश्य नामकं प्रथमं प्रकरणं, बाधबीज नामकं द्वितीयं प्रकरणं, तन्त्रशेष नामकं तृतीयं प्रकरणं। तत्र एवं प्रकारेण यथाक्रमं त्रिषु प्रकरणेषु नैकाः परिभाषाः नागोजी भट्टेन व्याख्याताः सन्ति। आसु परिभाषासु काश्चन परिभाषाः तत्र ज्ञापक सिद्धाः, काश्चन न्याय सिद्धाः, काश्चन वाचनिक्यः वचन रूपेण पठिताः भवन्ति। यासां परिभाषाणां चर्चा स्वयमेव मूले ग्रन्थकर्त्रा नागोजी भट्टेन कृता वर्तते। आदौ इदानीं ग्रन्थकारः नागोजी भट्टः मङ्गलं कुरुते, मङ्गलाचरणं करोति। मङ्गलाचरणं किमस्ति? मङ्गलपद्यम् इदानीम् उच्यते। नत्वा साम्बं शिवं ब्रह्म नागेशः कुरुते सुधीः बालानां सुखबोधाय परिभाषेन्दुशेखरम्। एतस्य पद्यस्य विविधासु टीकासु विविधानि व्याख्यानानि समुपलभ्यन्ते, किन्तु अस्माभिः छात्राणां कृते सामान्यतः इदं पद्यं व्याख्यायते, सामान्यं व्याख्यानम् अत्र प्रस्तूयते। सर्वादौ जिज्ञासा भवति, ग्रन्थस्य आदौ विषयान् विहाय मङ्गलं किमर्थं क्रियते? मङ्गलस्य किं प्रयोजनमस्ति? पुनश्च मङ्गलं कर्तव्यम् इत्यत्र प्रमाणं किमस्ति? कृतस्य मङ्गलस्य लेखनं किमर्थम् इति त्रिधा जिज्ञासा समुदेति। प्रथमं मङ्गलकरणस्य फलं किम्? मङ्गलं कर्तव्यम् इत्यत्र प्रमाणं किम्? कृतं यद् मङ्गलं तस्य लेखनं ग्रन्थादौ किमर्थम्? यतो हि अनुदिनम् अस्माभिः गृहात् यदा बहिर्गम्यते तदा अवश्यं मङ्गलाचरणं क्रियते।
गजाननं भूतगणादिसेवितम् इत्यादि रूपेण गणेशस्मरणं दुर्गास्मरणं श्रेष्ठदेवतायाः स्मरणम् अस्माभिः नमनं क्रियते, किन्तु लेखनं क्वापि न क्रियते। किन्तु ग्रन्थकर्तृभिः यदा मङ्गलम् अनुष्ठीयते कृतस्य मङ्गलस्य लेखनमपि प्रायेण अवश्यं क्रियते। क्वचित् ग्रन्थे मङ्गलं कृतं, लेखनं नैव कृतं। केनापि ग्रन्थकर्त्रा अन्यस्मिन् जन्मनि मङ्गलम् अनुष्ठितं, तेन ग्रन्थस्य परिसमाप्तिः विघ्नध्वंसः, किन्तु अवश्यं तत्र मङ्गलमस्ति इति अस्माभिः परिकल्प्यते। तदेव अत्रापि मङ्गलं क्रियतां, मङ्गलस्य लेखनं किमर्थम्, इयं जिज्ञासा समुदेति। क्रमेण तत्र जिज्ञासायाः समाधानं सर्वैः टीकाकृतभिः दत्तं। किं दत्तं? तत्र प्राच्य नव्य भेदेन मङ्गलस्य फलं शास्त्रेषु लिखितम्। तत्र प्राचीनाः नैयायिकाः वदन्ति मङ्गलाचरणस्य फलमस्ति ग्रन्थसमाप्तिः, तत्रापि विघ्नद्वारकग्रन्थसमाप्तिः। मङ्गलाचरणेन ग्रन्थस्य परिसमाप्तिर्भवति, किन्तु तत्र व्यापारः द्वारं विघ्नध्वंसः इति काचित् प्रक्रिया प्राचीनानां नैयायिकानां वर्तते। नव्याः वदन्ति मङ्गलाचरणेन केवलं विघ्नध्वंसो भवति, ग्रन्थपरिसमाप्तिः स्वप्रतिभादि कारणेन बुद्धिप्रतिभादि कारणकलापात् ग्रन्थसमाप्तिर्भवति इति नव्यानां मतम्। अर्थात् प्राचीनमते ग्रन्थसमाप्तिः फलं विघ्नध्वंसद्वारा, नव्यानां मते विघ्नध्वंस एव फलं, समाप्तिस्तु अन्य कारणेन भवति। एवं प्रकारेण तत्र शास्त्रेषु वर्णनम् अस्ति। अतएव भिन्न भिन्न रीत्या श्रुतेः परिकल्पनाः कृता वर्तते। नव्याः वदन्ति विघ्नध्वंस कामो मङ्गलम् आचरेत्, एवं रूपा श्रुतिः अस्माभिः अनुमीयते। प्राचीनाः वदन्ति समाप्ति कामो मङ्गलम् आचरेत्, एवं रूपा श्रुतिः अस्माभिः अनुमीयते। किन्तु मङ्गलम् अवश्यं करणीयं, मङ्गलस्य फलमस्ति, एवं प्रकारेण फलं प्रदर्शितम्। इदानीं मङ्गलं कर्तव्यं प्रमाणं किम्? यतोहि क्वापि श्रुतौ अस्मृतौ वा ईदृशं वचनम् अस्माभिः नैव दृश्यते। इदानीं यद् ग्रन्थादौ मङ्गलम् आचरणीयं, तदा तत्र उच्यते अत्र एका श्रुतिः अनुमीयते, श्रुतेर अनुमानं भवति। यथा पर्वतो वह्निमान् धूमादित्यत्र पर्वतं पक्षीकृत्य वह्निरनुमीयते, तत्र हेतु धूमः। तत्र धूमदर्शनेन पर्वते वह्निरनुमितिर्भवति। प्रकृते का हेतुः? तदा उच्यते शिष्टाचारः हेतुः। व्यासादयः ये शिष्टाः सन्ति भागवत्काराः, तैस्तावत् तत्तद्ग्रन्थेषु आदौ मङ्गलम् आचरितम्। तर्हि तेषां मङ्गलाचरणं दृष्ट्वा अस्माभिः अनुमीयते काचित् श्रुतिरस्ति, या श्रुतिः अस्मान् बोधयति। किं बोधयति? ग्रन्थस्य आदौ मङ्गलं कर्तव्यम्, अतः शिष्टाचारेण अनुमिता श्रुतिरेव मङ्गलस्य इति कर्तव्यतां बोधयति। अतएव अत्र पंक्ति वर्तते शिष्टाचारानुमित श्रुति बोधितेति कर्तव्यताकम्। अस्य विग्रह एवमस्ति
शिष्टानाम् आचारः शिष्टाचारः, शिष्टाचारेण अनुमिता शिष्टाचारानुमिता, शिष्टाचारानुमिता चासौ श्रुतिः शिष्टाचारानुमित श्रुतिः, शिष्टाचारानुमित श्रुत्या बोधिता इति शिष्टाचारानुमित श्रुति बोधिता, शिष्टाचारानुमित श्रुति बोधिता इति कर्तव्यता यस्य तत् इति शिष्टाचारानुमित बोधित शिष्टाचारानुमित श्रुति बोधितेति कर्तव्यताकम् किमस्ति मंगलम्, अर्थात मंगलस्य इति कर्तव्यतायां किं प्रमाणमस्ति? श्रुतिरेव मानम्, श्रुतिरेव प्रमाणम्। अतः इदानीं किं जातम्? मंगलस्य इति कर्तव्यतायां श्रुतिरूपं प्रमाणम् अस्माभिः लब्धम्। स्मृतयः तत्र तत्र सन्ति, पतंजलि भाष्यकारादि प्रणीताः तत्र स्मृतयः तत्र तत्र दृश्यन्ते। यथा पातंजल महाभाष्येपि मंगलार्थम् एतदेकम् आचार्यस्य दृश्यताम्, एवं प्रकारेण आदौ मंगलम् आचरणीयम् इति स्मृत्यापि बोधितम्। अतः प्रमाणं लब्धम्। मंगलाचरणस्य मंगलस्य फलं तावत् किमस्ति? निर्विघ्न ग्रंथ परिसमाप्तिः अथवा विघ्नध्वंसः फलमपि अस्माभिः अवगतम्। पुनः एका जिज्ञासा भवति, मंगलाचरणं कथं ग्रंथस्य आदौ लिख्यते? मंगल लेखनस्य किं फलम्? यतो हि व्यवहारे किं भवति, अस्माभिः यदा गृहात् बहिर्गम्यते अवश्यमेव मंगलं क्रियते, किन्तु तस्य लेखनं क्वचिदपि अस्माभिः न क्रियते। किन्तु ग्रंथकाराः यदा मंगलम् आचरन्ति तस्य लेखनं कुर्वन्ति, मंगलं लिपिबद्धं क्रियते ग्रंथकर्त्रा। तस्य मंगल लेखनस्य किं फलम् इति जिज्ञासा समुदेति। तर्हि लेखनस्य त्रिधा फलं व्याख्या ग्रंथेषु अस्माभिः समुपलभ्यते। प्रथमं फलं किमस्ति? शिष्य शिक्षा। तत्र यदा अस्माभिः कृतस्य मंगलस्य लेखनं विधीयते, मंगलं दृष्ट्वा अस्माकं शिष्याः शिक्षां गृह्णन्ति, तेषां शिक्षा भवति। शिक्षा नाम ज्ञान विशेषः। अतएव न्यायशास्त्रे उक्तं वर्तते, स्वकर्तव्यत्व प्रकारकं ज्ञानं शिक्षा। यथा कश्चन पिता प्रतिदिनं शिव पूजनं करोति, तत्पुत्रः पश्यति, सः किं जानाति, किम् अवगच्छति तेन? शिव पूजनं मम कर्तव्यं, स्वकर्तव्यम्। एवञ्च शिव पूजने स्वकर्तव्यत्व प्रकारकं ज्ञानमेव तस्य शिक्षा। तर्हि मंगलं स्वकर्तव्यम् एवं ज्ञानं शिष्याणां भवेत्। एतदर्थं ग्रंथकर्त्रा आचरितस्य मंगलस्य लेखनं क्रियते। अपरं फलं प्रतिपादितमस्ति। किं प्रतिपादितं? व्याख्यातॄणां श्रोतॄणां च अनुसंगतो मंगलाय च। यह व्याख्याता भवति, यथा अहम् इदानीं व्याख्याता। अस्माकं समेऽपि छात्राः इदानीं श्रोतारः सन्ति। तर्हि कश्चनपि व्याख्याता, कश्चनपि श्रोता वस्तुतः परिभाषारूपं विषयं पठितुं पाठयितुम् आगतः। किन्तु आदौ यदि मंगलं लिखितं तर्हि मंगलं विहाय साक्षात् परिभाषां नैव पाठयेत्। अवश्यमेव मंगलं पठति, मंगलपद्यं पाठयति,
तेन किं भवति? शिवस्य नमस्कारः, शिवस्य स्मरणं भवति, तेन तस्य मङ्गलं भवति, तस्य पुण्यं भवति। अनुसङ्गतः, अनुसङ्गतः इत्यस्य अभिप्रायः वर्तते फलान्तरेक्षया प्रवृत्तस्य फलान्तरे सम्बन्धः अनुसङ्गः। यथा किमस्ति, अहमिदानीं गृहं गच्छन् अस्मि, मध्ये मार्गम् अस्माकं गुरुः सम्प्राप्तः, अस्माकं काचित् जिज्ञासा आसीत्, सा जिज्ञासा अस्माभिः प्रोक्ता, तेन उत्तरं दत्तम्, अस्माकं जिज्ञासा समिता, तर्हि अयं लाभः जातः, अतिरिक्तः लाभः जातः। तर्हि फलान्तरेक्षया गृहगमनाय प्रवृत्तस्य अस्य जनस्य अपरमपि एकं फलं जातम्, अयमेव अनुसङ्गः। तर्हि परिभाषा पठने प्रवृत्तस्य, परिभाषा पाठने प्रवृत्तस्य शिक्षकस्य छात्रस्य एकम् अतिरिक्तं पुण्यरूपं फलं जातं शिवस्मरणेन। अतः अनुसङ्गतः मङ्गलाय अपि लेखनं क्रियते। इदं द्वितीयं। तृतीयं किं भवति? प्रयोजनम् अनुदिश्य मन्दोऽपि न प्रवर्तते। यदि प्रयोजनज्ञानं नास्ति, कस्मिंश्चिदपि कार्ये अस्माकं प्रवृत्तिर्न जायते। अतः प्रयोजनज्ञानम् अवश्यम् अपेक्षितं भवति। अतः महती ग्रन्थे तदा एव अस्माकं प्रवृत्तिः, यदा ग्रन्थाध्ययनस्य प्रयोजनम् अहम् अस्य अधिकारी अस्मि न वा, अहं पठितुं शक्नोमि न वा इति ज्ञानम् अपेक्षितं भवति। अस्माकम् इष्टाः विषयाः अत्र वर्णिताः सन्ति न वा इत्यपि ज्ञानम् अपेक्षितम्। एवञ्च अनुबन्धचतुष्टयनिरूपणमपि मङ्गलपद्ये भवति। एतदर्थमेव अत्र कृतस्य मङ्गलस्य लेखनं ग्रन्थकर्त्रा क्रियते। अतः इदानीं तिस्रः जिज्ञासाः अस्माभिः प्रोक्ताः। मङ्गलस्य फलं किमस्ति? मङ्गलस्य इति कर्तव्यतायां प्रमाणं किमस्ति? कृतस्य मङ्गलस्य लेखनं किमर्थमस्ति? एतत्त्रयमपि अस्माभिः प्रतिपादितम्। तर्हि अत्र कृतस्य मङ्गलस्य लेखनं ग्रन्थकर्ता नागोजिभट्टः करोति। तद्मङ्गलपद्यमस्ति किं? नत्वा साम्बं शिवं ब्रह्म नागेशः कुरुते स्तुतिः बालानां सुखबोधाय परिभाषन्तु शेखरम्। अस्य अन्वयः सुधिः नागेशः साम्बं शिवं ब्रह्म नत्वा बालानां सुखबोधाय परिभाषन्तु शेखरं कुरुते। अत्र सुधि इति ग्रन्थकर्तुः विशेषणम्। अत्र ग्रन्थकर्ता नागेशः। अतः सुधि नागेशः साम्बं शिवं ब्रह्म नत्वा बालानां सुखपूर्वक बोधाय अल्पायासेन बोधाय परिभाषन्तु शेखर नामकं ग्रन्थं कुरुते। सर्वादौ पदं किमागतं? साम्बं शिवं ब्रह्म नत्वा। साम्बम् इत्यस्य को अर्थः? अम्बा। अम्बा इत्यस्य माया इत्यर्थः। अम्बयति, जीवयति, सर्वं जगत् उत्पादयति, अर्थात् तत्र जगतः कारणम् अविद्या एव अद्वैतमते, माया एव। एवञ्च साम्बम् इत्यस्य माया सहितं, मायया सबलितम् इत्यर्थः। तत्र जिज्ञासा भवति, शिवं ब्रह्म नत्वा एतावदेव पर्याप्तं, साम्बम् इति विशेषणं किमर्थम्? अत्र सर्वैः टीकाकृतिभिः स्वस्वरीत्या व्याख्यातमस्ति। प्रथमं व्याख्यानम् इदं भवति, तत्र ब्रह्मणः नमस्कारः अत्र कृतः वर्तते।
नमस्कारः नमनं नतिर्नाम किम स्वावधिकोत्कृष्टत्व प्रकारकं ज्ञानानुकूलो व्यापारः। यथा देवदत्तः गुरुं नमति, अस्य को अभिप्रायः? देवदत्तः तथाविधं व्यापारं करोति जेन गुरोः अयं बोधः भवति अहम् एतदपेक्षया उत्कृष्टः। अहम् उत्कृष्टः इति बोध संपादनाय यह व्यापारः क्रियते सैव व्यापारः नतिः नमस्कारः उच्यते। स व्यापारः कीदृक् करशिरः संयोग रूपः। यदा अस्माभिः करशिरः संयोगः क्रियते तदा गुरुः किं जानाति? अहम् एतदपेक्षया उत्कृष्टः, अर्थात गुरौ उत्कृष्टत्वम् आगच्छति। अतः तस्य गुरोः उत्कृष्टत्व प्रकारकं ज्ञानं भवति। इदानीं ब्रह्म शुद्ध बुद्ध मुक्त स्वरूपं ब्रह्म कीदृशमस्ति? निर्गुणं, निष्प्रकारकं, निर्विकारं, निष्क्रियं। तर्हि तत्र कश्चन प्रकारः विशेषः नास्ति, तदा कथं तस्य नमस्कारः? एवमेव स्तुतिरपि न संभवति। स्तुतिर्नाम गुणवत्वेन अभिधानम्। तत्र ब्रह्मणि जे गुणाः सन्ति तत्तद् गुणप्रकारेण कथनमेव स्तुतिः। तत्र कश्चन गुणः एव नास्ति, तदा स्तुतिरपि न संभवति शुद्धस्य ब्रह्मणः। अतएव तत्र साम्बम् इति प्रोक्तम्। तदेव शुद्धं मुक्तस्वरूपं ब्रह्म यदा मायोपहितं भवति तदा स किं भवति? जगत् कारणं भवति। तत्र जगतः कारणता आगच्छति, तदा तत्र प्रकारः गुणः सर्वमपि अस्माभिः अवगम्यते। एवञ्च अम्बाना माया अविद्या तया सहितं साम्बम्। शिवम् इत्यस्य को अर्थः? सेते जगत् अस्मिन् इति शिवः, अर्थात जगतः लयस्थानं, लयाधिकरणम्। तर्हि लयस्य अधिकरणं किं भवति? उपादान कारणम्। यतः यद वस्तु उत्पद्यते तत्रैव लीयते। यथा घटादि कार्याणां कुत्र लयः? मृत्तिकायां लयः। तदवदेव सर्वस्यापि जगतः लयः कुत्र अस्ति? ब्रह्मणि। इदं कदा भवति उपादान कारणं? यत्र लयः तत्रैव उत्पत्तिः। एवञ्च सर्वस्यापि जगतः उपादान कारणं शिवः। किन्तु कदा भवति? यदा मायोपहितं भवति। साम्बं मायोपहितं अतएव जगदुपादानम् तथा विधं ब्रह्म नत्वा इत्यर्थः। एवमेव भूतिकारेणापि तत्र प्रोक्तमस्ति। तत्र निर्गुणस्य ब्रह्मणः सविकल्पक ज्ञान विषयत्वाभावात् आह साम्बमिति। तत्र व्याख्यानं कृतम् अम्बा प्रधानं तया सबलितं साम्बम् इत्यर्थः। तत्रापि प्रधान शब्देन माया एव अभिप्रेता। अतः प्रधानं माया अविद्या तया सबलितं साम्बं शिवं नत्वा इत्यर्थः। एकं व्याख्यानम्। अपरं व्याख्यानं लोके यथा प्रसिद्धं शिवः कः? विश्वेश्वरः। तत्र कया सहितः भवति सः? पार्वत्या। पार्वत्या साकं सर्वदा राजते। अतः अम्बा इत्यस्य को अर्थः? पार्वती। तया सहितं साम्बं शिवं विश्वेश्वरं कथं? परमात्म रूपं ब्रह्म स्वरूपं नत्वा इत्यर्थः। एवं प्रकारेण तत्र पार्वती सहितं शिवं परमात्म रूपं विश्वेश्वरं नत्वा इत्यर्थः। एकं व्याख्यानं। मध्ये अन्यदपि व्याख्यानमस्ति।
किन्तु एकमेव व्याख्यानम् अन्यदहं प्रस्तौमि। अन्यत् किमस्ति, अत्र ग्रन्थकर्ता कः अस्ति? नागोजिभट्टः। स इदानीं स्वपितरं नमति, मात्रा साकं स्वपितरं नमति। नागोजिभट्टस्य पिता कः आसीत्? शिवभट्टः, शिवः। तस्य माता सती देवी, एवञ्च अम्बा माता। तया सहितं साम्बं शिवमित्यस्य स्वपितरं शिवभट्टं कथं भूतं? ब्रह्मस्वरूपं परमात्मस्वरूपं नत्वा इत्यर्थः। एवञ्च नागोजिभट्टः स्वमात्रा साकं पितरं नमतीत्यर्थः। अत्र एका जिज्ञासा भूतिकारेण प्रतिपादिता, यत् साम्बं शिवमिति उच्यते चेत् तत्र नागोजिभट्टस्य माता अथवा नागेशस्य पितृमाता इति संदेहः भवति। का माता अत्र गृह्यते? तत्र उपस्थितत्वात् समीपे किमस्ति? शिवं, तस्य माता एव ग्राह्या। तस्य माता गृह्यते चेत् नागेशस्य पितामही इति आगच्छति, अर्थात् स्वपितामह्या साकं स्वपितरं नमति इत्यर्थः भवति। तदा व्याख्या कर्तृभिः प्रोक्तं, चिन्ता नास्ति। कुले किं का श्रेष्ठा भवति? पितामही। अतएव धर्मशास्त्रे सर्वादौ पिंडदानं कस्य वर्तते? पितामह्या एव वर्तते। अतः तस्याः नमनमपि उचितमेव इति व्याख्यानं कृतं। केनापि अन्यदपि व्याख्यानं कृतं। बाल्यकाले एव अस्य ग्रन्थकर्तुः माता मृता, अतः मृतमातृकस्य नागेशस्य मातेव पालनं पितामही कृतवती, अतः कार्तज्ञेन तस्याः नमनं करोति नागोजिभट्टः। एवं व्याख्यानं वर्तते। किन्तु अस्य माता धर्तुं शक्यते न वा इत्यत्र किं उक्तं टीकाकृतिभिः? तदा टीकाकाराः वदन्ति, नतिकर्तुः ग्रन्थकर्तुः नागोजिभट्टस्य मातापि धर्तुं शक्यते। कथं धर्तुं शक्यते? तत्र एकः परिष्कारः वर्तते। किं को परिष्कारः? इदानीं वदतु भवान्। एवमस्ति, पूर्वं शृणोतु। किमस्ति? सनिरूपकार्थक शब्दः यः वर्तते, सनिरूपकार्थकं पदं किञ्चिदस्ति, तत्समीपे यदि किञ्चित् षष्ठ्यन्तं पदं, तदा तु षष्ठ्यर्थ प्रकृत्यर्थ निरूपितमेव गृह्यते। यत्र षष्ठ्यन्तं पदं नास्ति, साहित्यबोधकं सहादिपदं वर्तते, तदा कामचारः। यथा एकं स्थलं वदामि। एकं स्थलमस्ति, देवदत्तस्य मातरं नमति। किमस्ति? देवदत्तस्य मातरं नमति। अत्र मातृपदार्थः यः वर्तते, मातृत्वं सनिरूपकः अर्थः सः। अर्थात् मातृत्वं यत् किञ्चिन्निष्ठ जन्यता निरूपितमेव भवति। यदि यस्याः स्त्रियः कश्चन पुत्रः काचित् पुत्री नास्ति, तदा सा माता वक्तुं न शक्यते। अतः मातृत्वं सनिरूपकम्। तर्हि किं निरूपितम् अत्र मातृत्वं ग्राह्यम् इति जिज्ञासायां षष्ठ्यन्तं पदमस्ति। देवदत्तस्य इत्यत्र षष्ठी, तत्प्रकृतिः देवदत्त इति, तदर्थः देवदत्त पदार्थः, तन्निरूपितमिव मातृत्वं ग्राह्यम्, अन्य निरूपितं मातृत्वम् अस्माभिः नैव गृह्यते। किन्तु यत्र षष्ठ्यन्तं पदं नास्ति, साहित्यबोधकं सः वा पदं वर्तते, तत्र साहित्यानुयोगी निरूपितमेव मातृत्वं ग्राह्यम् इति कश्चन नियमो नास्ति।
अन्य निरूपितम अपि मातृत्वम अस्माभिः धर्तुं शक्यते। प्रकृते किमस्ति? साम्बं शिवम्। अत्र षष्ठी नास्ति। अत्र साहित्य बोधकं पदं सह इति पदं, सह इत्यस्य सादेशः जातः, सह इति पदं, तस्य अर्थः साहित्यं। साहित्यस्य प्रतियोगी अम्बा पदार्थः, अनियोगी कः? शिव पदार्थः। यतोहि तत्र अम्बा प्रतियोगिक साहित्यानियोगी शिवः इति बोधः। अतः तत्र साहित्यानियोगी यः शिवः वर्तते तन्निरूपितं मातृत्वमेव ग्राह्यमिति न। नति कर्तृ नागेश निरूपितमपि मातृत्वं धर्तुं शक्यते। अतः अत्र अम्बा माता सती देवी तया सहितं शिवं शिवभट्टं नत्वा इत्यर्थोऽपि कर्तुं शक्यते। एवं स्थितिः वर्तते। इदानीं साम्बं शिवं ब्रह्म इत्यस्य व्याख्यानम् एवं प्रकारेण कृतं वर्तते। पुनः अत्र सुधी इति पदं दत्तं, स्वविशेषणं सुधी। किमर्थं दत्तम् इति जिज्ञासा भवति। आत्मप्रशंसा तु नैव करणीया, तदा उच्यते आत्मप्रशंसायै सुधीति विशेषणं नोपात्तम् अपितु अस्य ग्रन्थस्य अनुपादेयत्व निरासाय। अयं ग्रन्थः केन प्रणीतः? सुधी नागेशेन प्रणीतः। अत्र सम्यक् विषयाः प्रतिपादिताः सन्ति। अयं ग्रन्थः पाठकानाम् अस्माकं समेषाम् अत्यन्तम् उपादेयः उपयोगी इति बोधनाय सुधी इति विशेषणं दत्तम्। अत्र बह्व्यः कथाः सन्ति, तत्र न गच्छामि। अस्य ग्रन्थस्य अनुपादेयत्व निरासाय सुधीरिति विशेषणम्। पुनः एकः विषयः आगच्छति, नागेशः इति कथम्? स्वनामोच्चारणं कृतं, तत्तु नैव युक्तम्। स्मृतिवचनं किं वदति? आत्मनाम गुरोर्नाम नामाति कृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्य कलत्रयोः। अर्थात एतेषां नामानि श्रेयस्कामः न गृह्णीयात्। एवं स्मृतिवचनम् आगतम्। आत्मनाम गुरोर्नाम, प्रकृते किं कृतं नागेशेन? आत्मनाम गृहीतम्। अत्र प्रत्यवायः भवति। स्मृतिवचन विरोधः अस्य उत्तरे एवं प्रोच्यते। अत्र ग्रह धातु उच्चारणे प्रयुक्तः। न गृह्णीयात् इत्यस्य को अर्थः? नोच्चारयेत् इत्यर्थः। अत्र उच्चारणं निषिद्धं, लेखनं नैव निषिद्धं। ग्रंथकर्त्रा मंगलपद्ये स्वनामनः उच्चारणं न कृतम्, अपितु किं कृतं? लेखनं कृतम्। अतः लेखने अत्र दोषो नास्ति। अत्र बहूनि समाधानानि तत्र बहुभिः प्रदत्तानि, किन्तु अत्र एकं मुख्यं समाधानं किमस्ति? गूढार्थदीपिका। परिभाषेन्दुशेखरस्य पेरी सूर्यनारायण शास्त्रिणा प्रणीता सा टीका वर्तते। तस्यां टीकायाम् अत्यन्तम् उत्तमं व्याख्यानं दत्तं। तेन प्रोक्तं, किं प्रोक्तम्? इदं तावत् सामान्यवचनं। किम्? आत्मनाम गुरोर्नाम नामाति कृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्य कलत्रयोः। इदं तावत् सामान्यवचनम्, उत्सर्गवचनम्। एतस्य वचनस्य अपवाद वचनमपि तत्र स्मृतिग्रन्थे समुपलभ्यते। किमस्ति? वदतु एकवारं। श्राद्धे विवाहे संकल्पे। किमस्ति? श्राद्धे विवाहे संकल्पे अथापत्कालादिषु क्वचित् स्वनाम ग्रहणं कुर्वन् श्रेयस्कामोऽपि न दोष भाग। एवं प्रकारेण वचनम् अपवाद वचनम् स्मृति ग्रंथे समुपलभ्यते। अर्थात श्राद्धे विवाहे संकल्पे आपत्कालादिषु। अत्र आदिपदेन प्रतिज्ञावाक्यमपि धर्तुं शक्यते।
अत्र प्रतिज्ञा कृता नागोजी भट्टेन परिभाषेन्दु शेखरम कुरुते। अतः येषु स्थलेषु स्वनाम ग्रहणं कुर्वन् श्रेयस कामः दोषम न भजते दोष भाग न भवति। इदं तावत् विशेष वचनम्। अनेन विशेष वचनेन सामान्य वचनस्य बाधः यथा वृद्धिरेचीति विशेष सूत्रेण आद्गुणः इत्यस्य बाधः भवति, तद्वदेव स्मृति ग्रंथेषु अत्रापि तत्र विशेष वचनेन सामान्य वचनस्य बाधो भवति। अतः अत्र प्रतिज्ञा वाक्ये स्वनाम ग्रहणं केन कृतं? नागोजी भट्टेन। सह श्रेयस कामः इदानीं दोषभाक् न भवति। अतः इदं समाधानं तु अत्यन्तम् उत्तमं। किमर्थं? कैश्चित् उच्यते लेखनेपि सूक्ष्मोच्चारणं भवत्येव। अतः अत्र दोष उच्चारणार्थेपि दोषः। एतावता इदं समाधानं देयमिति भाति। एवञ्च अन्यत् किमस्ति? इदानीं नागेश अग्रे बालानां सुखबोधाय परिभाषेन्दु शेखरं कुरुते। अत्र बालानां सुखबोधाय, बालानाम् इत्यस्य को अर्थः? तत्र अधीत कौमुद्यादिकत्वे सति विशिष्ट प्रतिभावन्तः परिभाषार्थ ग्रहणे समर्था ये सन्ति ते बालः तेषां सुखबोधाय। सुखबोधाय इत्यस्य बहुधा व्याख्यानं न्यायशास्त्रे अस्ति। अत्र एकं व्याख्यानम् एवमास्ति सुखस्य बोधः सुखबोधः। तर्हि सम्यक् न भवति, यतोहि केवलं सुख विषयकः बोधः तत्तु अत्र नापेक्षितं। शास्त्रेषु केवलं सुखस्य बोधः नैव अपेक्षितः। सुखेन बोधः, तर्हि सुखेन कश्चन बोधः न भवति। भवति सुखेन बोधः न भवति, कष्टं तु भवदेव। तदा एकं व्याख्यानमस्ति अनायासेन बोधः, आयासं विनैव बोधः तदपि न सम्भवति। ग्रन्थाध्ययने आयासः तु भवत्येव। अतः अत्र सुख शब्दस्य अल्पायासे लक्षणम्, अर्थात् अल्पायासेन बोधाय। बालानां परिभाषार्थ विषयकः अल्पायासेन बोधः स्यात्। एतदर्थं परिभाषेन्दु शेखरं कुरुते। यतोहि एका जिज्ञासा आदौ एव कृता वर्तते। परिभाषार्थ तत्व प्रतिपादकाः भाष्य कैयटादि आकर ग्रंथाः सन्ति। सत्सु एषु ग्रंथेषु अतिरिक्तस्य अस्य परिभाषेन्दु शेखर ग्रंथस्य का आवश्यकता है? तर्हि उत्तरं दत्तं बोद्धॄणां प्रतिपत्ति सौकर्याय भाष्यादि ग्रंथात् परिभाषार्थाध्ययने कष्टं भवति पाठकानाम्। अतएव पाठकानां प्रतिपत्ति सौकर्याय बोधे सुगमता भवेत्। अतएव अयं ग्रन्थः रचितः। तदेव अत्र वदति बालानां सुखबोधाय परिभाषेन्दु शेखरं कुरुते। अत्र परिभाषेन्दु शेखर शब्दस्य द्विधा अर्थः उक्तः वर्तते। एकं तावत् शिवस्य विशेषणं। परिभाषेन्दु शेखर शब्दस्य आवृत्तिः क्रियते। परिभाषेन्दु शेखरं परिभाषेन्दु शेखरम्। एकः परिभाषेन्दु शेखर शब्दः ग्रन्थं वक्ति। अपरं शिवस्य विशेषणं। कथं विशेषणं? परितः भासते इति परिभाषा। परिभाषश्चासौ इंदुः चंद्रमा चंद्रमाः इति परिभाषेन्दु। सः शेखरः शेखरे यस्य मस्तके यस्य सः किमस्ति? परिभाषेन्दु शेखरः तं शिवमित्यर्थः। किन्तु अत्र एकः प्रश्नः समायाति। परितः भासते इति परिभाषा। परिभाषा इति तस्य कथं भवति? भास व्यक्तायां यत्तु भासते इति अर्थः दीप्ति स तु दन्त्यः। अत्र मूर्धन्यः कथं?
तर्हि धातूनाम् अनेकार्थत्वात् यह धातु व्यक्तायां वाचि वर्तते सैव इदानीं दीप्तौ अपि भवितुम् अर्हति। एवं एकं शिवस्य विशेषण। अपरं ग्रन्थस्य नाम परिभाषा एव इंदुः परिभाषेन्दुः रूपक। अत्र समासः केन भवति? मयूरव्यंजकादयश्च अथवा परिभाषा इंदुरिव उपमित समासः इति परिभाषेन्दुः। सः शेखरे मस्तके यस्य ग्रन्थस्य मस्तके परिभाषा भवति किम्? तदा उच्यते अत्र मुख्यः तत्र परिभाषा मुख्या वर्तते, अतः मस्तके धृतत्वारूपः। एवञ्च परिभाषेन्दु शेखरः ग्रन्थः तं कुरुते इत्यर्थः। अत्रापि एकः प्रश्नः, अस्य ग्रन्थस्य फलं किमस्ति? बालानां सुखबोधः। सुखबोधः केषां भवति? बालानां। तर्हि कर्तृभिप्राये क्रियाफले आत्मनेपदम्। अत्र तु परगामी क्रियाफलं वर्तते। कथम् आत्मनेपदम्? तदा उच्यते मुख्यं फलम् अत्र विवक्षितं। कुत्र? स्वरितितः कर्तृभिप्राये क्रियाफले। यथा ऋत्विजः यजन्ति, यजनस्य यदि दक्षिणाफलं स्यात् तर्हि दक्षिणाफलं कस्य भवति? ऋत्विजां भवति। आत्मनेपदेन भाव्यं प्रथमैपदं कथं? तदा उच्यते तद् मुख्यं फलं नास्ति। मुख्यं फलं किमस्ति? तत्र यागेन अदृष्टं स्वर्गादिः। स च कस्य भवति? यजमानस्य। परगामी क्रियाफलमस्ति, अतएव तत्र प्रथमैपदम्। प्रकृतेऽपि किमस्ति मुख्यं फलं? सुखबोधः नास्ति, स्वकृत्यनुवृत्तिः। ग्रन्थकारः स्वकृत्यनुवृत्ते ग्रन्थं करोति। अथवा बालानां यस्तावत् सुखबोधः तज्जन्यं फलम् अत्र ग्रन्थकर्तुः इष्टं, तच्च फलं कर्तृगामी क्रियाफलम्, अतएव आत्मनेपदम्। अथवा अन्यत् समाधानं दत्तं। किं सूत्रमस्ति? उपयोगेषु। तर्हि प्रकथनम् अत्र अस्ति। अत्र प्रकृष्टं कथनं व्याख्यानं, तत्रापि आत्मनेपदं भवति। अतः अत्र एवं प्रकारेण आत्मनेपदं कृतं विद्यते। अस्तु, अग्रे किञ्चित् पठामि।